श्रीमद्भागवत् दशमस्कन्ध अथैकादशोऽध्यायः श्रीशुक उवाच गोपानन्दादयश्रुत्वा द्रुमयोः पततोरवं तत्रा जग्मुः कुरुश्रेष्ठनिर्घातभयशङ्कितः भूम्यां निपतितौ तत्र ददृश्यूर्यमलार्जुनौ बभ्रूमुस्तदविज्ञाय लक्ष्यं पतनकारणम् उलूखलं विकर्षन्तं दाम्नाबद्धं च बालकं कस्येदं कुत आश्चर्यमुत्पात इति कातरः बाला उचूरनेनेति तिर्यगतमुलूखलं विकर्षतामध्यगेन पुरुषावप्यचक्ष्मही न ते तदुक्तं जगृहोर्नघटेतेति तस्य तत् बालस्योत्पाटनं तर्वोः केचित्सन्दिग्धचेतसः उलूखलं विकर्षन्तं दाम्नाबद्धं स्वमात्मजं विलोक्यनन्दः प्रहसद्वदनो विमुमोचः गोपीभिः स्तोभितो नृत्यद्भगवान् बालवत् क्वचित् उद्गायति क्वचिन्मुग्धस्तद्वशो दारुयन्त्रवत् बिभर्ति क्वचिदाज्ञप्तः पीठकोन्मानपादुकम् बाहुक्षेपञ्च कुरुते स्वानाञ्च प्रीतिमावहन् दर्शयंस्तद्विदां लोक आत्मनो भृत्यवश्यतां व्रजस्योवाहवैहर्षं भगवान् बालचेष्टितैः क्रीणीहि भोः फलानीति श्रुत्वा सत्वरमच्युतः फलार्थी धान्यमादाय ययौ सर्वफलप्रदः फलविक्रयिणी तस्य च्युतधान्यं करद्वयम् फलैरपूर यदरत्न फल भाणमपूरी चरितीरगत भग्नार्जुनमताहवयत रामं चोहिणीदेवी क्रीडंत बालकृशं नोपेयाता यदा क्रीडा संगे न पुत्रक यशोद प्रेशयामास रोहिणीपुत्रवत्सलांसा बालेरवेलहाग्रज यशोदाजोहवित्कृष्णं पुत्रस्नेहस्नुतस्तनी कृष्णकृष्णारविन्दाक्ष क्रुष्न, तात एहि स्तनं पिब अलं विहारैः क्षुक्षान्तः क्रीडाश्रान्तोऽसि पुत्रक हे रामा सानुजः कुलनन्दन प्रातरेव कृताहारस्तद्भवान् भोक्तुमर्हति प्रतीक्षते त्वां दाशार्ह भोक्ष्यमाणो व्रजाधिपः एह्यावयोः प्रियन्धेहि स्वगृहान् यातबालकः धूलिधूसरिताङ्गस्त्वं पुत्रमज्जनमावह जन्मर्क्षमद्य भवतो विप्रेभ्यो देहि गाः शुचिः पश्य वयस्यांस्ते मातृमृष्टान् स्वलङ्कृतान् स्नातः कृताहारो विहरस्व स्वलङ्कृतः इत्थं यशोदा मत्वा सुतं स्नेहनिबद्धधिर्नृप हस्ते गृहीत्वा सह राममच्युतं नीत्वा स्ववाटं कृतवत्यथोदयं गोपवृद्धामहोत्पाताननुभूय बृहद् बृहद्वने नन्दादयः समागम्य व्रजकार्य ममन्त्रयन् तत्रोपनन्दनामाह गोपो ज्ञानवयोऽधिकः देशकालार्थतत्त्वज्ञः उत्थातव्यमितोऽस्माभिर्गोकुलस्य हितैषिभिः आयान्त्यत्र महोत्पाता बालानां नाशहे मुक्तः कथञ्चिद्राक्षस्या बालघ्न्या बालको ह्यसौ हरेरनुग्रहान्नो चक्रवाते न चक्रवातेन नीतोऽयं दैत्येन विपदं वियत् शिलायां पतितस्तत्र परित्रातः सुरेश्वरैः यन्न म्रियेतद्रुमयोरन्तरं प्राप्य बालकः असावन्यतमो वापि तदप्यच्युतरक्षणम् रिष्टो व्रजं नाभिभवेदितः बालानुपादाय यास्यामोऽन्यत्र सानुगा वनं वृन्दावनं नाम पशव्यं नवकाननं गोप सेव्यं पुण्याद्रितृणवीरुधम्

गोधना पुरस्कृत शुंगाण्पय सर्वतुषेण महता युपुरता कृष्णलीला जगुप्रीता निष्क सुवासस तथा यशोदारोहिण्या शकटमास्थित रेजु कृष्णराम तत्क्रवणोत्सुक वृन्दावनं सम्प्रविश्य सर्वकालसुखावहं तत्र चक्रुर्व्रजावासं शकटैरर्धचन्द्रवत् वृन्दावनं गोवर्धनं यमुनापुलिनानि च वीक्ष्यासीदुत्तमा प्रीतिराममाधवयोर्नृप एवं व्रजौ कसां प्रीतिं यच्छन्तौ बालचेष्टितैः कलवाक्यैः स्वकालेन वत्सपालौ बभूवतुः अविदूरे व्रज भुव सह गोपाल दारक चारयामा सतुर्वत्सा नाना क्रीड़ा परछद क्वचिवादय तो वेणु क्षेपण क्षिपत क्वचि क्वचि पाद किंकि क्वचि कृत्रिम गोवृष वृषाण नर्दंत युयुधा ते परस्पर अकृत्यतर्जंतुश्चेतु कदचिद यमुनातीरे वत्सारय स्वै वयस आगमत तं वत्सूम वीक्ष्य वत्सूथगत हरी दर्शयन बलदेवाय शनिमुग्धईवासद गृही काभ्यांगूलमच्युत भ्रमय्वा कपीत्थाग्रे प्राइणोदगतजीवत सकथर्महाय पाप्यम पौ वीक्ष्य विस्मता शशंसु साधु साध्वी देवाश पिसंतुष्टा बभुवु पुष्पर्षिण तौ वत्साल भूत सर्वोकल सराश गो वत्चारय विचेतु स्व स्व वत्सकुल सर्वे एकदा। गत्वा जलाशयाभ्याशं पाययित्वा पपुर्जलं ते तत्र ददृश्युर्बाल महासत्त्वमवस्थितं तत्र सुर्व्रजनिर्भिन्नं गिरेः शृङ्गमिवच्युतं सवैबको नाम महानसुरो बकरूपधृक् आगत्य सहसा कृष्णं तीक्ष्णतुण्डोग्रसद्बली कृष्णं महाबकग्रस्तं दृष्ट्वा रामादयोर्भकः बभूवुरिन्द्रियाणीव विना प्राणं विचेतसः तन्तालुमूलं प्रदहन्तमग्निवद् गोपालसूनुं पितरं जगद्गुरोः चच्छर्दसद्योतिरुषाक्षतं बकस्तुण्डेन हन्तुं पुनरभ्यपद्यत तमापतन्तं सनिगृह्य तुण्ड्योर्दौर्भ्याम्बकं कंससखं सतां पतिः पश्यत्सु बालेषु ददारलीलया मुदा वहोवीरणवद्दिवौकसां तदा बकारिं सुरलोकवासिनः समाकिरन्नन्दनमल्लिकादिभिः समीडिरे चानकशङ्खसंस्तवैस्तद्वीक्ष्य गोपालसुताविसिस्मिरे मुक्तंबका स्यादुपलभ्य बालका रामादयः प्राणमिवैन्द्रियो गणः स्थानागतं तंपरीरभ्य निृता प्रणीय वत्सान्रजमेत्य तज्जगु श्रुवा तद्स्मता गोपा गोप्य चाचा प्रिया दुता प्रीतमीवत्सुक दीक्षितेक्षण अहोबता से बाहवो मृत्यवोभव अप्यासी विप्रीय ततम पूर्व य अथाप्यभिभवंत्येनम नैवते घोर दर्शन जिघांसयनमासाद्य नश्यन्त्यग्नौ पतंगवत् अहो ब्रह्मविदां वाचो ना सत्यः गर्गो यदाह भगवान् नन्वभावी तथैव इति नन्दादयो कृष्णरामकथामुदा कृष्णराम कथां भववेदनाम् एवं विहारौ कौम जह तुर्व्रजे नीलायन श्रीमद्भागवते महापुराणे परमहंसहितायां दशमस्क पूर्वाधे वत्सको नामदोध्याय श्रीकृष्णार्पणमस्तु